विश्वानि देववयुनानि विद्वान् युजोऽध्यस्मज्जुहुराणमेनः भोजिष्ठान्ते नम भुक्तिं विधेम प्रवशुक्राय भानवे भरध्वं हव्यं मतिञ्चाग्नरे सुपूतं यो देव्यानि मानुषा जनो गुंषि अन्तर्विश्वानि विद्मना जिघाति अच्छागिरो मतयो देवयन्ति अग्नीयन्ति द्रविणं भिक्षमाणाः भोजिष्ठान्ते नवमुक्तिं विधेम भो देवि दीपरूपस्थं कर्मसाक्षी ह्यविघ्नकृत् यावत्कर्म समाप्तिः स्यात् तावत् त्वं सुस्थिरो भव भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद् घोरादिव्यज्योति नमोऽस्तु ते। ॐ स्वस्ति।